हरि ओं। नमः सर्वेभ्यः बन्धुः। तथास्तु संस्कृत अकादमी भवतां सर्वेषां हार्दम् अभिनन्दनं करोति। अद्य वयं NCERT रुचिरा प्रथमभागस्य अध्ययनं तस्य प्रारम्भं करिष्यामः। षष्ठवर्गाय एतत् पाठ्यपुस्तकं वर्तते। रुचिरा प्रथमो भागः षष्ठवर्गाय संस्कृतपाठ्यपुस्तकम्। अत्र एतस्य सामान्येन परिचयः वर्तते, तद्वयम् अत्र द्रष्टुं शक्नुमः। पाठानुक्रमणिका सर्वादौ भवति। पाठानुक्रमणिका इत्युक्ते अस्मिन् पाठ्यपुस्तके कति पाठाः सन्ति, तेषां पाठानां नामानि, पुनः सामान्येन परिचयः पाठैः सह इति वयम् अद्य पश्यामः। पाठानुक्रमणिका इति लिखितं वर्तते। पाठानुक्रमणिका इति पुनः पुरोवाक् यद्वयं पूर्वं दृष्टवन्तः इदानीम् अत्र आसीत्। येपि अस्य पाठ्यपुस्तकस्य सम्पादनम् इत्यादिकं कृतवन्तः सन्ति, तेषां प्रस्तावना इत्युक्ते भूमिकारूपेण अत्र पुरोवाक् वर्तते। पुनः पुरोवाचानन्तरं भूमिका अस्ति। भूमिका अस्य पाठ्यपुस्तकस्य प्रस्तावनारूपेण वर्तते। पुरोवाक् मध्ये कथम् अस्य पाठ्यपुस्तकस्य निर्माणं जातं, का परिकल्पना अस्मिन् आसीदिति, पुनः भूमिकायां तु अस्य पाठ्यपुस्तकस्य पाठानां विषये काचन प्रस्तावना वर्तते। अनन्तरं पाठ्यपुस्तकस्य मङ्गलाचरणं। वयम् अस्माकं भारतीयसंस्कृतौ सभ्यतायां यत्किमपि कार्यस्य यस्य कस्यापि प्रारम्भं कुर्मः, मङ्गलाचरणेन तस्य आरम्भः भवति। तद् भगवतः नामरूपेण भवतु वा, कस्यापि मङ्गलश्लोकरूपेण भवतु वा, अथवा वेदमन्त्ररूपेण भवतु। वयम् एवमेव अस्य पाठ्यपुस्तकस्यापि मङ्गलाचरणम् अत्र पश्यामः। पुनः अनन्तरं भवति प्रथमः पाठः। तत्र शब्दपरिचयरूपेण प्रथमः पाठः वर्तते। शब्दपरिचयः, शब्दानां परिचयः कथं भवति। द्वितीये पाठेपि शब्दानां परिचयः, पुनः तृतीये पाठेपि शब्दानां परिचयः। तर्हि त्रिषु अपि पाठेषु पुंलिङ्गस्त्रीलिङ्गनपुंसकलिङ्गशब्दानां, यतोहि संस्कृतभाषायां लिङ्गत्रयं भवति, पुंलिङ्गं, पुनः स्त्रीलिङ्गम्, अनन्तरं नपुंसकलिङ्गम्, एवं प्रकारेण लिङ्गत्रयं। तेषु ये सामान्येन अस्माकम् उपयोगी शब्दाः, एवं तु सर्वे शब्दाः अपि उपयोगिनः एव, किन्तु प्रथमस्तरे वयं बालकानां कृते, छात्राणां कृते केषां शब्दानाम् उपयोगं कर्तुं शक्नुमः शिक्षणकाले, तत्सर्वम् अत्र सङ्ग्रहः वर्तते। चतुर्थे पाठे विद्यालयः इति नाम्ना कश्चन पाठः वर्तते। अत्र विद्यालयसम्बद्ध केचन शब्दाः, पुनश्च वाक्यानि सन्ति। एवं प्रकारेण पुनः वृक्षाणाम् उपरि, वृक्षाणाम् अत्यन्तं महत्त्वभूतं स्थानं भवति अस्माकं जीवने, अतः वृक्षाः इति पञ्चमे पाठे उक्तं। पुनः समुद्रतटः इति अग्रिमः पाठः वर्तते, षष्ठः पाठः। समुद्रतटः इत्युक्ते समुद्र यदस्ति तस्य कूलं यद्भवति, तटः भवति, तर्हि समुद्रतटः। बकस्य प्रतीकारः इति एका कथा वर्तते। कथारूपेण अयं सप्तमः पाठः उक्तः। पुनः सूक्तिस्तबकम्। सूक्तिस्तबकम् इत्युक्ते अत्र नीतिश्लोकाः, सूक्तयः काचन सन्ति। तर्हि तेषु नीतिश्लोकेषु एतद् भवति। स्तबक इत्युक्ते पुष्पगुच्छवद् यद् भवति खलु, तद् पुष्पगुच्छवद् एतत् सर्वमपि सूक्तिस्तबकम् इति अत्र उक्तम्। इत्युक्ते अष्टमः पाठः भवति सूक्तिस्तबकः। पुनः क्रीडास्पर्धा। क्रीडास्पर्धा इति अग्रिमस्य पाठस्य नाम। अस्मिन् पाठे क्रीडाविषये, स्पर्धाविषये, पुनः कृषिकाः, कर्मवीराः, अस्माकं कृषिकाणां विषये अत्र उक्तं वर्तते। येपि अस्माकं कृषिकाः सम्पूर्ण
भारतवर्षे विभिन्नेषु वातावरणेषु स्थित्वा परिस्थितिषु स्थित्वा अस्माकं भारतस्य पुनश्च अन्येषामपि स्थानानां देशानां तेषां कृते एते अन्नम् उत्पादयन्ति, भोजनस्य व्यवस्थां कल्पयन्ति इति कृत्वा कृषिकाः ये सन्ति ते कर्मवीराः, कर्मसु वीराः कर्मवीराः ते भवन्ति। तर्हि अनन्तरम् 11 पाठः भवति पुष्पोत्सवः। पुष्पोत्सवरूपेण यतोहि पर्यावरणस्य उपरि एकः विषयः वृक्षस्य आसीत् खलु, वृक्षाः, तर्हि तद्वदेव पुष्पोत्सवः, पुष्पाणाम् उत्सवः कश्चन पुष्पोत्सवः यथा वसन्तकालः भवति तदानीं पुष्पाणां सर्वत्रापि प्रसृतिर्भवति इति पुष्पोत्सवरूपेण अत्र 11 पाठः। पुनः 12 पाठः भवति दशमः त्वमसि। एषापि कथा वर्तते। पुनः विमानयानं रचयाम इति गीतमस्ति, विमानयानं रचयाम। तो विमानयानं रचयाम इति एतदपि अस्माकं 13 पाठः अत्र वर्तते अस्मिन् पाठ्यपुस्तके। अहः अह च एतदपि किञ्चित् उत्तमः पाठः कश्चन अस्ति। यदा वयम् अग्रे प्रत्येकं पाठस्य यदा वयम् अध्ययनं करिष्यामः तदानीम् एतेषां सर्वेषामपि तत्र अवगमनम् अस्माकं भविष्यति। पुनः मातुलचन्द्र एतदपि बालगीतमस्ति। विमानयानं रचयाम इत्यपि बालगीतमस्ति। एवं मातुलचन्द्र एकाकी एवं कृत्वा कश्चन इदं गीतमस्ति। एवं प्रकारेण 15 पाठाः सन्ति। अस्माकं रुचिरा प्रथमे भागे 6ठ कक्षायाः यत् पाठ्यपुस्तकमस्ति तत्र अस्माकं 15 पाठाः भवन्ति। 15 पाठानाम् अनन्तरं परिशिष्टमस्ति। परिशिष्टे तु कारकविभक्तिपरिचयः, शब्दरूपाणि धातुरूपाणि च। कारकविभक्तीनां परिचयः कश्चन भवति। पुनः कानिचन शब्दरूपाणि, कानिचन धातुरूपाणि अत्र उक्तानि सन्ति इत्यपि वयं यदा पृथग्रूपेण पाठानामध्ययनं पुनः सम्पूर्ण एतद् पाठ्यपुस्तकस्य सम्पन्नतानन्तरं वयं परिशिष्टस्यापि किञ्चित् दर्शनम् अवलोकनं करिष्यामः। एवं प्रकारेण अस्माकम् एतद् पुस्तकमस्ति रुचिरा प्रथमो भागः इति। तर्हि रुचिरा प्रथमो भागः अस्य पुस्तकस्य वयं सामान्येन पाठानुक्रमणिकायाः किञ्चित् दर्शनम् अवलोकनं कृतवन्तः। एवं षष्ठवर्गाय संस्कृतपाठ्यपुस्तकमिदम् अस्य वयं नैरन्तर्येण अवलोकनं चर्चां करिष्यामः। अस्तु, नमो नमः। जयतु संस्कृतं, जयतु भारतम्।